ॐ नमो भगवत्यायै सर्वत्रयायै लोक्याप्रतिविशिष्टाय बुधाय ते नमः। तद्यथा ॐ ब्रूं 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 शोधाय शोधाय विशोधाय विशोधाय असमसमन्त अवाव स्फारद गति गगन स्वभाव विशोधे अभिसिञ्चातु मम सर्वतथागतसुखतपरवचान अमृताभिषेकैर्महामुद्रामन्त्रपदैः आहार आहार मम आयुर्सुन्दराणि शोधय शोधय विशुदय विशुदय गगन स्वभाव विशुदे उष्णीषा विजाय परिशुदे सहस्ररश्मि संचोदिते सर्वतथागता अवलोकिनि षट् पारिमिता पारिपूराणि सर्वतथागता माते दश भूमि प्रतिष्ठिते सर्वतथागता हृदय अधिष्ठान अधिष्ठिते मुद्रे मुद्रे महामुद्रे वज्रकाय संहतान परिशुदे सर्वकर्म आवरण विशुदे प्रतिनिवर्ताय मम आयुर्विशुदे सर्वतथागता समाय अधिष्ठान अधिष्ठिते ॐ मुनि मुनि महामुनि बीमुनि बीमुनि महाबीमुनि मति मति महामति ममाति सुमाति तथा ता भूत कोटि परिशुदे विस्फुट बुद्धि शुद्धि हे हे जय जय विजय विजय स्मार स्मार स्फार स्फार स्फारय स्फारय सर्वभूताधिष्ठान अधिष्ठिते शुद्धे शुद्धे भूते भूते वज्रे वज्रे महावज्रे सुवज्रे वज्रे गर्भे जय गर्भे विजय गर्भे वज्र ज्वाला गर्भे वज्रोद्भावे वज्रसंभावे वज्रे वज्रिणि वज्रं भावतु मम शरीरं सर्वसत्त्वानंश्च कायपरिशुद्धि भवन्तु मे सदा सर्वगतिपरिशुद्धिश्च सर्वतथागतश्च मम समाश्वासयन्तु बुद्ध्या बुद्ध्या सिद्ध्या सिद्ध्या बोधय बोधय विबोधय विबोधय मोचय मोचय विमोचय विमोचय शोधय शोधय विशोधय विशोधय समन्तं मोचय मोचय समन्त रश्मि परिशुद्धे सर्वतथागत हृदय अधिष्ठान अधिष्ठिते मुद्रे मुद्रे महामुद्रे महामुद्र मंत्रपदैः स्वाहा। दले ताननलो आयाचिकलो परवचान अमृत अभिषेकैरसे नचनलो अभिखेकेरसे लग्जुमिदि तेदि अभिषेकैरसे तेटेमो निसेच रादि सोमिबे नामिसुम्बा केहि सेमिदिगी 남지디 데 라송밀로 송섭베 디나 세접인베 아니니 속예베베 하야sob다 아비 셰이가이라세 나치나 아비 케게라세 라미 야소미디 임베 다니 다 ngalotardubo 아비 셰이가이르세 아니 디 임베 델렌 아월로키니 샤트 파리미타 파리푸라니 세미니 샤트 세미니 두 데 파리미타 세미니 파릴데친마 세미니 데 파릴데친마 두세 고니디 샤트 세미니 임베 델레 타줄레기 젠두수 데 판디타다 텔로서 젠기 데디나로 두릭나 베베 남임베 데토토 굴레 라피미 잠치 테판 남브라게메기 가 자와디아님 칠리게라 데민도세 슈니 다디나로 촉된 남달로 다디나로 다제 나로 어제제 데 스파라 랍뎁다 디게시 제 담마진 마투치발로 젠두스디 입지 데다 촉된 남달로 장다라 가데 제가베라 데 낭수 입에 다니지 디쇼 피도 시슈니 라소.